श्री स्वामी समर्थ. गणपती अथर्वशीर्ष. ध्यान मंत्र. वक्रतुंड महाकाय सूर्यकोटी समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा. शांती मंत्र. ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रं पश्यमार्भिर्जत्राः स्थैर्यं वैश्यं देवहितं यदायुः. ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नक्षत्र अरिष्टनेमिः स्वस्ति न बृहस्पति ददातु. ओम शांतिः शांतिः शांतिः. मूल मंत्र. ओम नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव केवलं सर्वखल्विदं ब्रह्मासि. त्वं साक्षादात्मासि नित्यं ऋतं वचनी सत्यं वचनी. अवत्वं माम् अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयसत्त्वं चिन्मयः त्वामानन्दसत्त्वं ब्रह्ममयः. त्वं सच्चिदानन्ददित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि. त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वजगदितं तत्तो जायते सर्वजगदितं त्वत्तिष्ठति सर्वजगदितं त्वयि लयमेषयति सर्वजगदितं त्वयि प्रत्योति. त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि. त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः. त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः. त्वां योगिनी ध्यायेन्नेति नित्यं. त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्त्वं इन्द्रं त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं बहिर्भुवस्वरम्. गणादिपूर्वमूर्च्छानि वर्णादिं तदन्तरम् अनुस्वरः परतरः अर्धनितुलसितं तोरणिं श्रद्धम्. एतत्त्वानुस्वरूपं गकारो पूर्णरूपम् अकारो मध्यरूपम् अनुस्वार श्वातरूपं बिन्दुरुतरूपं नादा सन्धानं सहिता संध्या शोषा गणेशविद्याः. गणका ऋषिः निचूर्तगायत्री छन्दाः. गणपति देवता. ओम गणपतये नमः. ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशं कुशं धारणिं रदं च वरदं हस्तबिभ्राणं शक्धोजन् रक्तलम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवज्जगत्कारमच्युत आविर्भूतं च सृष्टियोदे प्रकृति पुरुषात् परैव ध्यायति नित्यं स योगी योगिनां वरः. नमो रातपये नमो गणपते नमः प्रमादपते नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः. फलश्रुति. एतद् अथर्वशीर्षयोऽध्यये स ब्रह्मभूयो कल्पते स सर्वसुखमेधते स सर्वविघ्न प्रबाधते स पञ्चमहापापात् प्रमुच्यते. सायं धियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति. सायं प्रातः प्रयुजानो अपापो भवति सर्वद्राधियानो पापी पविघ्नो भवति. धर्मार्थकाममोक्षं च वन्दति. इदम् अथर्वशीर्ष शिष्यान् देहं यो यदि माध्यासयति
सपापीयान् भवति सहस्रवर्तनात् यं यं कामं दीते तं तं तमेन साधयते अनन्यगणपतिम् विश्चित्तं स वाग्मी भवति चतुर्थमन् श्रम जपति स विद्यावान् भवति इत्यर्थवाक्यं ब्रह्मावर्णनं विद्यात् न बिभ्यति कदाचनेति यो दुर्वाङ्कुर्जितं स वैश्रवणोपमो भवति यो लार्जयति स यशवान् भवति स मेधावान् भवति यो मोदक सहस्रेण यजति स वचति फलं वाप्नोति यः साज्य समीभजति स सर्वलभते अष्टब्रह्माणां सम्यग्रह्यत्वां सर्ववर्चस्वी भवीत सूर्यग्रहे महानद्यां प्रतिमासन्धिनो वा जपत्वा सिद्धमन्त्रो भवति महाविद्यात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति यः एवम् इदम् इत्युपनिषद शान्ति मंत्र ॐ भद्रं कर्णिभिः शृणुयाम देवाः भद्रं पश्यन्मार्भिर्जत्राः स्थैर्यङ्गतुष्टवासाः तनूभिः वैशं देवहितं यदायुः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पुष्यः विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु ॐ शान्तिः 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 ॐ सहनावन्तु सहना भुक्तुं सवीर्या कुर्वावहे तेजस्विनावधीतमस्तु मा द्विषावहे ॐ शान्तिः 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 गणपति अथर्वशीर्षं संपूर्णम्। आज अंगारकी चतुर्थी आहे। एकदा तरी गणपती अथर्वशीर्ष पठन करावे। श्री स्वामी समर्थ। ओम गणपतये नमः। ओम गणपतये नमः। ओम गणपतये नमः।